श्री हनुमत् ताण्डवस्तोत्रं वन्दे सिन्दूरवर्णाभं लोहिताम्बरभूषितं रक्ताङ्गरागशोभाढ्यं शोणापुच्छं कपीश्वरं भजे समीरनन्दनं सुभक्तचित्तरञ्जनं दिनेशरूपभक्षकं समस्तभक्षरक्षकं सुकण्ठकार्यसाधकं विपक्षपक्षबाधकं समुद्रपारगामिनं नमामि सिद्धकामिनं सुशङ्कितं सुकण्ठभुक्तवान् हि यो हितं वच स्तवमाशु धैर्यमाश्रयात्र वो भयं कदापि न इति प्लवङ्गनाथभाषितं निशम्यवान् राधिनाथ आपशं तदा स रामदूत आश्रयः सुदीर्घबाहुलोचनेन पुच्छगुच्छशोभिना भुजद्वयेन सोदरीं निजां सयुग्ममास्थितौ कृतौ हि कोसलाधिपौ कपीशराजसन्निधौ विदहजेशलक्ष्मणौ समे शिवं करोत्वरं सुशब्दशास्त्रपारगं विलोक्य रामचन्द्रमाः कपीशनाथसेवकं समस्तनीतिमार्गकं प्रशस्य लक्ष्मणं प्रति प्रलम्बबाहुभूषितः कपीन्द्रसख्यमाकरोत् स्वकार्यसाधकः प्रभु प्रचण्डवेगधारिणं नगेन्द्रगर्वहारिणं फणीशमातृगर्वदृशस्य वासनाशकृत् विभीषणेन सख्यक्रुद्धिदेहजातितापहयत् सुकण्ठकार्यसाधकं नमामि यातु दत्तकं नमामि पुष्पमौलिनं सुवर्णवर्णधारिणं गदायुधेन भूषितं किरीटकुण्डलान्वितं सुपुच्छगुच्छतुच्छलङ्कदाहकं सुनायकं विपक्षपक्षराक्षसेन्द्रसर्ववंशनाशकं रघुत्तमस्य सेवकं नमामि लक्ष्मणप्रियं दिनेशवंशभूषणस्य मुद्रिकाप्रदर्शकं विदेहजातिशोकतापहारिणं प्रहारिणं सुसूक्ष्मरूपधारिणं नमामि दीर्घरूपिणं नभस्वदात्मजेन भास्वता त्वया कृता महासहायता यया द्वयोर्हितं ह्यभूस्त्वकृत्यतः सुकण्ठापतारकं रघुत्तमो विदेहजां निपात्यवालिनं प्रभुस्ततो दशाननं कलम् इमं स्तवं कृजेऽग्नियः पठेत् सुचेतसा नरः कपीशनाथसेवको भुनक्ति सर्वसम्पदः प्लवङ्गराजसत्कृपा कटाक्षभाज नः सदा न शत्रुतो भयं भवेत् कदापि तस्य नुस्त्विह नेत्राङ्गनन्दधरणी वत्सरेऽनङ्गवासरे लोकेश्वराख्यभट्टेन हनुमत्ताण्डवं कृतम् इति श्री हनुमत्ताण्डवस्तोत्रम्।